ओम नमो वेङ्कटेशाय अन्तरिके नमस्कारम् ईरो वीडियो श्रीदत्तहृदयम् ओम श्री दत्तात्रेयाय नमः ओम दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकम् नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् अत्रिपुत्रं महातेजं मुनिवन्द्यं जनार्दनं द्राम्बीजं वरदं शुद्धम् ह्रीं बीजेन समन्वितं त्रिगुणं त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवाससं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप् ङ्गं मायामुक्तं जगत्पतिम् निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं ध्यात्वा देवं महात्मानं विश्ववन्द्यं प्रभुं गुरुं किरीटकुण्डलाभ्यां च युक्तं राजीवलोचनम् चन्द्रानुजं चन्द्रवक्त्रं रुद्रम्न्द्रादिवन्दितं नारायणविरूपक्षदत्तात्रेय नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थितप्रभो निरञ्जनमहायोगिन् दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा स्थावरं जङ्गमात्मानं दत्तात्रेय नमोऽस्तु ते ऐन्द्र्यां पातु महावीर्यो व्याह्न्यं प्रणवपूर्वकं यां यां दत्तात्रिजो रक्षेन् निरृत्यां भक्तवत्सलः प्रतीच्यां पातु योगीशो योगिनां हृदये स्थितः अनिल्यां वरदशम्भुः कौबेर्यां जगतः प्रभुः ऐशान्यां पातु मे रामो ऊर्ध्वं पातु महामुनिः षडक्षरो महामन्त्रः पात्वधस्ता जगत्पिता ऐश्वर्यपङ्क्तिदो रक्षेत् यदुराजवरप्रदः अकारादिक्षकारान्तः सदा रक्षेत् विभुस्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदं दत् तं दत्तं पुनर्दत्तं यो वदेद्भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाच भूता दाकिनी काकिनी तथा ब्रह्मराक्षसवेताला बालभूतकः गच्छन्ति पठनादेव नात्रकार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेन्नरः జన్మ్యుదీతం తీధ్వా సుఖం ప్రాప్నతి భక్తిమాన్ ఇది శ్రీ దత్తహృదయం సంపూర్ణం ప్లీజ్ సబ్స్క్రైబ్ ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు